सुमनसवन्दितसुन्दरि माधरि चन्द्रसहोदरि हे ममये मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुलभाषिणि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदनकामिनि आ आदिलक्ष्मि सद पालय मा आदिलक्ष्मि सद पालय माकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमोद्भवमङ्गलरूपिणि मन्त्रनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि ध्यानलक्ष्मि सद पालय मा ध्यानलक्ष्मि सद पालय मा जय वरवर्णिनि वैष्णविभागविमन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रदनानविकासिनि शास्त्रसुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि सद पालय मा धैर्यलक्ष्मि सद पालय जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये वन्दित लोकसुते हरिहर सेवित तापनिवारिणि गजलक्ष्मीरूपेण पालय मा गजलक्ष्मीरूपेण पालय माकघवाहिनि मोहिनि चक्रिणि रागविवर्धिनि गानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषितगानसुते कलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि तु पालय सन्तानलक्ष्मि तु पालय जय कमला सद्गतिदायिनि न काशिनि गानमये अनुदिनमार्जितकुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधरास्तुतिवैभवन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मिसदपालय माम् विजयलक्ष्मि सदपालय मा प्रणतसुरेश्वरि भारती भार्गवि शोकविनाशिनिरत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमाहृतः हास्य मुखे नवनिधिदायिनि कलिमलः हस्तमुके जय जय हे मधुसूदनकामिनि विद्यालक्ष्मि सद पालय मा विद्यालक्ष्मि सद पालय मा धिमि धिमि दिन्दिमिन्दि मिदिुन्दुविनाद सम्पूर्णमये गुमघुमघुङ्कुमघु निनादसुवाद्यनुते वेदपुराणितिहासुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय मां धनलक्ष्मीरूपेण इति श्री अष्टलक्ष्मीस्तोत्रं सम्पूर्णम्